महाभाष्ये अस्ति, यदि पुण्यस्य अनुकरणं कुर्मः चेत् पुण्यं प्राप्नुमः, पापस्य अनुकरणं कुर्मः पापं प्राप्नुमः। नमो नमः मित्राणि, हिम संस्कृतवार्तायाः अस्मिन् कार्यक्रमे भवतां हार्दिकम् अभिनन्दनं स्वागतमस्ति। अहमस्मि डॉक्टर अमनदीप शर्मा। अद्य अस्मिन् विशेषकार्यक्रमे अस्माकम् अतिथिः अस्ति महोदयः चौधरी चरण सिंह विश्वविद्यालये संस्कृतविभागे समन्वयकः अस्ति। महोदयस्य नाम वयं जानीमः। महोदयस्य नाम अस्ति प्रोफेसर डॉक्टर वाचस्पति मिश्र महोदयः। महोदयः हिमाचलप्रदेशे धर्मशालायां केन्द्रीय विश्वविद्यालये संस्कृतविभागे एकस्मिन् कार्यक्रमे आगतः अस्ति। अद्य महोदयानां हिमाचलप्रदेशे वयं स्वागतं कुर्मः। महोदयस्य पूर्वं दायित्वम् उत्तरप्रदेशसंस्कृतसंस्थाने अध्यक्षपदे आसीत्। प्रसन्नतायाः विषयः अस्ति यद् महोदयस्य अत्र आगमनमस्ति। तो महोदयः नमस्कारः। मत्पक्षतः संस्कृतसप्ताहस्य शुभाशयाः। एषः कार्यक्रमः संस्कृतसप्ताहस्य सम्पूर्तिसत्ररूपेण अत्र आयोजितः आसीत्। तत्रैव संस्कृतस्य का सामयिकी उपयोगिता अथवा वदामः किमर्थं संस्कृतम् अस्मिन् विषये अत्र परिचर्चा आसीत्। तदत्र अस्माभिः एकं विषयं स्वीकृत्य किं संस्कृते ज्ञानं विज्ञानम् अस्ति नास्ति, किं संस्कृतस्य प्रभावः अन्यासां भाषाणाम् उपरि अस्ति नास्ति, किं सङ्गणकविषये अथवा व्यक्तित्वनिर्माणे संस्कृतस्य काचित् उपयोगिता अस्ति नास्ति, अथवा संस्कृतिप्रवाहः कथं भवेत्, भारते संस्कृतिः कथम् आगच्छेत् अस्मिन् विषये या एतदर्थं संस्कृतस्य काचित् उपयोगिता अस्ति नास्ति, एतस्मिन् विषये सर्वेषु विषयेषु अत्र अद्य अस्माभिः परिचर्चा विहिता। पुनः संस्कृतं किमर्थं दैवीवाक् कथ्यते, उक्तं न दण्डीमहाभागेन संस्कृतं नाम दैवीवाक् अनुवाख्यातः महर्षिभिः। पुनः कथं राष्ट्रवैभवाय राष्ट्रं परं वैभवं नेतुं किमर्थं संस्कृतं भवेत्, संस्कृतस्य का उपयोगिता परं वैभवाय, अत्रापि अस्माभिः अद्य चर्चा कृता। पुनश्च यत् सारांशः आसीत् संस्कृतं भारतस्य आत्मा। तो एतान् विषयान् एतान् शीर्षकान् अस्माभिः अद्य अत्र शीर्षकत्वेन परिगृह्य अत्र सर्वैः सह श्रोतृभिः सह चर्चा विहिता, छात्रैः सह परिचर्चा विहिता। जी महोदय, बहु सम्यक् अस्ति। भवताम् अत्र हिमाचलप्रदेशे आगमनमस्ति। भवतां सम्यक् अनुभवः अस्ति संस्कृतक्षेत्रे। उत्तरप्रदेशे अस्माभिः दृष्टं यद् भवतां तत्र अध्यक्षतायां बहु उत्तमं कार्यम् अभवत्। तो हिमाचलप्रदेशे अपि किं किं करणीयम् अस्माकं मार्गदर्शनं भवेत्, तथा च अस्माकं ये अत्र दर्शकाः सन्ति तेषामपि मार्गदर्शनं भवेत्। पश्यतु किमस्ति मुख्यम् एकं तु अस्माकं सौभाग्यमस्ति अत्र। एतत् सौभाग्यमस्ति यद् यथा संस्कृतभाषा द्वितीयराजभाषारूपेण स्वीकृता अस्ति हिमाचलप्रदेशेन, तो अत्र अस्माभिः सर्वैः संस्कृत अनुरागिभिः अत्र कश्चित् परिश्रमः करणीयः स्यात्। यतो केवलं कैश्चित् अक्षरैः अथवा आज्ञया परि आज्ञया वा एवं काचित् एवम् उद्घोषणा जाता चेत् संस्कृतं राजभाषा न भवति। यावत् पर्यन्तं शैशवकालात् संस्कृतस्य अभ्यासः न कार्यते, तो एतदर्थम् अस्माभिः परिवारेषु शिक्षकेषु सर्वत्रैव ये भी संस्कृत अनुरागिणः सन्ति तैः अस्माभिः कश्चित् पुरुषार्थः करणीयः भविष्यति। मया किं कृतमासीत्, उत्तरप्रदेश संस्कृत संस्थानस्य यदा मम पार्श्वे दायित्वम् आसीत् तत्र मुख्यं किम् आसीत्, अस्माभिः येपि प्राथमिकशिक्षकाः आसन् तत्र तेषां प्रति जनपदम् अस्माभिः कश्चित् अभ्यासः कार्यतः संस्कृतसम्भाषणस्य। तस्य लाभः कः जातः, एकदा अस्माकं माननीय प्रधानमन्त्री महाभागः वाराणस्यां तत्र संसदीयक्षेत्रे यदा प्राप्तवान्, तो तत्र ये प्राथमिककक्षायाः ये छात्राः आसन् तेन महाभागेन सह संस्कृतभाषायां सम्भाषणं कृतवन्तः। अन्यच्च संस्कृतश्लोकान्, संस्कृतसूक्तीन्, संस्कृतगीतान् श्रावितवन्तः। तत् कथं जातं, यद् अस्माभिः ये अध्यापकाः आसन् प्राथमिकशिक्षायां ते एवं बोधिता अभ्यासः कारितः तेषां यत् संस्कृतं कठिनं नास्ति, यथा अन्या भाषा वक्तुं समर्थाः सन्ति तथैव वयं संस्कृतस्यपि भाषणं कर्तुं शक्नुमः। पुनश्च यदि भाषणं भवति पुनः आत्मविश्वासः अपि जागर्ति।
तो मम विचारे यदि संस्कृतम् अत्र राजभाषा अस्ति चेत् अस्माभिः सर्वकारस्य माध्यमेनपि अन्यत् स्वीयेन पुरुषार्थेनपि ये प्राथमिकविद्यालयाः सन्ति तत्र अस्माभिः कथमपि संस्कृतस्य आरम्भः करणीयः भविष्यति। तो एतदेव मम अत्र सन्देशः अस्ति, वयं सर्वे मिलित्वा अस्य परिणामम् आनयामः। जी, निश्चयेन वयं पश्यामः उत्तरप्रदेशे एकः कार्यक्रमः इदानीमपि चलति। प्रतिस्तरे संस्कृतसम्भाषणस्य वर्गाः भवन्ति। तो वयमपि पश्यामः यत्र उत्तमरीत्या तस्य वार्ताः मिलन्ति, तो बहु प्रसन्नता भवति। तथा च देशस्य बहवः जनाः स्वगृहे स्थित्वा एव संस्कृतस्य अध्ययनं कुर्वन्ति। तेषां वाचिकं यद् अभ्यासः भवति तदपि तासु कक्षासु भवति। तो तस्य विषये कथं चिन्तनम् आगतम् एतदपि भवन्तः बोधयन्तु। किं जातम् अस्मिन् पश्यतु, अस्माभिः एवं चिन्तितं सर्वे संस्कृताध्ययनं भारतीयसंस्कृतेः परिज्ञानं वाञ्छन्ति, परं सर्वेषां पार्श्वे समयपि नास्ति, साधनमपि नास्ति, ते गमनागमनं कृत्वा संस्कृतकेन्द्रं प्राप्नुयुः। तो एका सूक्तिः अस्ति कि प्यासे के पास कुआं जाना, यः पिपासितः अस्ति स कूपं गच्छति, एवमपि भवेत् यत् कूपः पिपासितस्य पार्श्वे गच्छेत् चेत् अस्माभिः एका योजना कृता, मिस् काल् योजना। तो एकः अङ्कः आसीत्, तं यदि कश्चित् नुदति चेत् मिस् काल् भवति, पुनः अस्माकं संस्थानस्य शिक्षकः तस्य पार्श्वे तदेव तद् गूगल् फार्म् आगच्छति, गूगल् फार्म् स परिपूरयति, तेन अनुसारेण पुनः संस्कृतशिक्षकः तस्य किञ्चित् साक्षात्कारं नयति यत् कथं तस्य परिज्ञानम् अस्ति, पुनः तस्य कक्षा चलन्ति, पुनः तत्रापि स्तराः सन्ति, प्रथमस्तरः द्वितीयस्तरः। तो एवं कृत्वा बहवः एवं पश्यामः वयं, ये वैज्ञानिकाः सन्ति, क्रीडकाः सन्ति, ये सामान्याः सन्ति, येषां विषये वयं कल्पनां कर्तुं न शक्नुमः यद् एते संस्कृतं पठिष्यन्ति, तेपि तत्र गृहिण्याः, अन्ये विद्यार्थिनः, छात्राः, अन्यविषयकाः छात्राः सन्ति, तेपि संस्कृतं पठन्ति। तो तस्मिन् एतदेव भवति यद् मिस् काल्, अधुना तु तद् अहं वदामि, यत्र मम श्रोतारः सन्ति शृण्वन्ति तस्य प्रचारं कर्तुं शक्नुवन्ति, संस्कृतसम्भाषण.com। अहं पुनः वदामि, संस्कृतसम्भाषण.com एषा एका वेब्सैट् अन्तर्जालमाध्यमः अस्ति। तत्र गत्वा स्वकीयं पञ्जीकरणं कुर्वन्ति चेत् पुनः पञ्जीकरणान्ते अस्माकं यद् शिक्षकाः सन्ति संस्थानस्य, ते सम्पर्कं करिष्यन्ति, पुनश्च स्वेच्छानुसारं यथा तस्य इच्छा भवति। अस्मिन् एकः अवसरः अन्यपि अस्ति, भवान् यस्मिन् समये पठितुम् इच्छति, अन्यद् येन स्तरेण पठितुम् इच्छति। एवमस्ति, भवान् एवं वाञ्छति अहं केवलं प्राथमिकं पठितुम् इच्छामि, पुनः भवान् वाञ्छति प्राथमिकम् अध्ययनं मम अस्ति, अहं किञ्चित् गम्भीरम् अध्ययनं कर्तुं वाञ्छामि। तो तदनुसारेण तत्र कक्षाः निर्धारिताः भवन्ति और समयं कश्चित् प्रातःकाले 8 वादने वाञ्छति, कश्चित् सायङ्काले 8 वादने वाञ्छति, कश्चित् मध्याह्ने वाञ्छति। तो मध्याह्ने घण्टात्रयं तु कश्चित् अवकाशस्य समयः भवति, यदा वयं भोजनं विश्रान्तिं कुर्मः, नो चेत् प्रातःकाले सायङ्काले तत्र निरन्तरं कक्षाः चलन्ति, अन्यत् योग्याः अध्यापकाः तत्र अध्यापयन्तः सन्ति। सम्यक्, बहु सम्यक् अस्ति। इतोपि एका जिज्ञासा अस्ति, वयमपि हिमाचलप्रदेशे संस्कृतपत्रकारितायाः क्षेत्रे कार्यं कुर्मः। बहु इदानीं 4 वर्षेभ्यः प्रायः एतत् कार्यं प्रतिदिनं दैनिकरूपेण प्रचलति। संस्कृतवार्ता इति अस्माकं पत्रमस्ति, दैनिकं पत्रमस्ति। तत् कृते किं किं कर्तुं शक्यते एतदपि दर्शकाः चिन्तयन्ति, बहवः अस्माकं पत्रकारबान्धवाः सन्ति। पश्यन्तु महाभाग, एकं तु येपि अस्य सञ्चालकाः सन्ति, भवान् अन्यश्च भवतां सहयोगिनः सर्वेपि वर्धापनार्हाः, भवन्तः धन्याः। एषः कार्यक्रमः महान् पुण्यशाली कार्यक्रमः वर्तते। किं भवति पश्यतु, यथा भवान् हिमसंस्कृतवार्तां चालयति, तथैव अन्ये यथा सन्ति, कश्चित् तत्र तिष्ठति मेरुस्थले, तो मेरुसंस्कृतवार्तां स चालयति। वार्ता तु ता एव भवन्ति। भवान् कमपि समाचारपत्रं पश्यति तो एवं नास्ति कि भिन्नाः समाचाराः भवन्ति, भवान् तत्र सोशल मीडिया मध्ये अथवा इलेक्ट्रानिक मीडिया मध्ये पश्यतु, समाचाराः ते भवन्ति, अलं प्रस्तुतीकरणस्य प्रकारः भिन्न भवति। तो मम सन्देशः तो एषः एव अस्ति, येपि संस्कृतकार्यकर्तारः सन्ति सर्वत्र, ते भवत्पक्षतः प्रेरणां गृहीत्वा, भवतां कार्यं दृष्ट्वा प्रेरणां नीत्वा स्वस्वक्षेत्रे एतादृशमेव किमपि कार्यक्रमं चालयन्ति। यथा मेरुस्थले अस्ति तो मेरुसंस्कृतवार्ताः,
द्रविणभारते सन्ति द्रविणसंस्कृतवार्ताः, बङ्गे सन्ति बङ्गसंस्कृतवार्ताः। पुनश्च यथा भवतां संस्कृतवार्ताः सन्ति तत्रैव किञ्चित् स्वप्रकारेण किञ्चित् वैविध्यम् आनीय तेपि प्रचारं प्रसारं। पुनश्च यथा भवतां परिक्षेत्रम् अधुना वर्धितम् अस्ति, तेषां परिक्षेत्रं वर्धितं भविष्यति। तो एवं शनि शनि पुनश्च एषः अपि पश्यतु, एका वार्ता एषा अस्ति। पूर्वं तु अत्रापि शून्यम् आसीत्, अधुना शून्यं तु नास्ति। भवान् तु कार्यं सम्यक् करोति एव। अन्यच्च कानिचित् पत्राणि अपि सन्ति, तानि पत्राणि अपि नियमितानि सन्ति, संस्कृतस्य पत्राणि। तो एवम् अस्ति यद् अधुना अस्माकं पार्श्वे दृष्टिद्वयमस्ति। एकं तु अर्धं जलं रिक्तम् अस्ति, चषकः अर्धः रिक्तः, द्वितीयमस्ति अर्धं तु पूरितम्, अधुना अर्धम् अन्यत् पूरणीयमस्ति। तो भवान् तु सम्यक् चालयति एव, कानिचन पत्राणि तु चलन्ति एव। तो पुनः भवतः अनुकरणं कृत्वा महाभाष्ये अस्ति, यदि पुण्यस्य अनुकरणं कुर्मः चेत् पुण्यं प्राप्नुमः, पापस्य अनुकरणं कुर्मः पापं प्राप्नुमः। तो यदि पुण्यस्य भवतः अनुकरणं कुर्मः चेत् सर्वेपि पुण्यशालिनः भवन्ति। अतः एष एव मम आग्रहः अस्ति, येपि अस्माकं श्रोतारः अन्येषु प्रदेशेषु सन्ति तेपि स्वस्वप्रदेशे एतद् प्रारम्भे लघुप्रयासमेव कुर्मः, पुनः सर्वेषां मिलित्वा कश्चित् महान् प्रयासः भवितुम् अर्हति। अन्ते अस्माकं दर्शकेभ्यः किं सन्देशमस्ति? एकः एव सन्देशः अस्ति, येपि संस्कृतं पठन्ति, संस्कृतं गायन्ति, संस्कृतं शृण्वन्ति, ते सर्वेपि धन्याः सन्ति। ते एव भारतस्य उद्धारं कर्तुं समर्थाः सन्ति। यदा कदापि भारतस्य उद्धारः भविष्यति तत्र यदि कश्चित् उपायः अस्ति, स एकः उपायः अस्ति संस्कृतं। यतोहि भारतस्य नाम एव एषः एव अस्ति, संस्कृते रतः। भा इत्यस्य अर्थः ज्ञानम्, और ज्ञानम् अस्ति संस्कृते, अन्यत्र कुत्रापि ज्ञानमेव नास्ति। परा विद्या या काचित् विद्या अस्ति संस्कृतभाषायामेव अस्ति। तो यः कश्चित् संस्कृतं पठति स एव भारतीयः अस्ति, अन्ये तु सर्वे इण्डियान् सन्ति। तो अतएव सर्वे मत्पक्षतः एकं तु अहं सर्वानपि धन्यान् वदामि, अन्यच्च सर्वेभ्यः मम शुभाशयाः। संस्कृतदिवसस्य, संस्कृतसप्ताहस्य, संस्कृतपक्षस्य, संस्कृतमासस्य, संस्कृतवर्षस्य मम शुभाशयाः। धन्यवादाः सर्वेभ्यः दर्शकेभ्यः। पुनः नूतनेन प्रकल्पेन तथा च नूतनया वार्तया पुनर्मिलामः। तावत्पर्यन्तं धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्।